पद्मवर्ण प्रभासाय यशसा ज्वलन्ते श्रेयं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव रक्षोध बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपयतुमान् देवसगकीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम्। भूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात्। गन्धद्वारां वराधर्षां नित्यपुष्टां करेषिणे। ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकोतिं वाचः सत्यमशेमहे। पशूनां रूपमन्नस्य महि श्रीष्टयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनी। आपसृजन्तो स्नग्धानि चक्ले तव समे गृहे। च देवीं मातरं श्रियं वासय मे कुले। आर्द्रायः कर्णे यष्टिं पिङ्गलां पद्ममालिनी। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनी। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। मावह जातवेदो लक्ष्मी मनपगामिनी। यस्यां हिरण्यं प्रभूतं गावो दास्यो श्वान् विन्देयं पुरुषानहम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। श्रिये जात श्रेय आनिरेयाय श्रेयं वयो जरद्रभ्यो दधाति। श्रियं वसाना अमृतत्वमायन् भवन्ति सत्या समिथा मितद्रौ। श्रिय एवैनन्तच्छ्रियामा दधाति। सन्ततमृचा वषत्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिः। एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। भूमिर्भूम्ना द्यौर्वरिणान्तरिक्षं महित्वा उपस्थे देव्यदितेऽग्निमन्नादमन्ना यादधे आयङ्गौः पृश्निरक्रमीदसनन् मातरं पुनः पितरं च प्रयान् स्वाहा। त्रिपुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रात्यस्य वहाद्यभिः अस्य प्राणादपानत्यन्तश्चरति रोचना यज्ञन्महिषः स्वाहा। यत्त्वा क्रुद्धः परोवपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्तोद्दीपयामसि। यत्ते मन्युपरोत्तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन्। मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी। ब्रह्मवर्चसा पितॄणां श्रोत्रं चक्षुर्मणः। देवी हिरण्यगर्भिणी देवी प्रसोदरी। सदने सत्यायने सिद्धा। समुद्रवती सावित्री हनो देवी मह्यकी। महोधरणे महोव्यधिष्ठा। शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे। इन्द्रपत्नी व्यापिनी सुरसरिदिह। वायुमते जलशयने श्रियन्धाराय सत्यन्दोपरिमेदिने। सोपरिधत्तङ्गाय विष्णुपत्नीं महें देवीं माधवीं माधवप्रियां। लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां। धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। शृण्वन्ति श्रोणाममृतस्य गोपां। पुण्यामस्य उपशृणोमि वाचम्। महें देवीं विष्णुपत्नीमजोर्यां। प्रतीचीमेनागं हविषा यजामः। यथा विष्णुरुगायो विचक्रमे। महीं दिवं पृथिवीमन्तरिक्षं। तच्छ्रोणयति श्रव इच्छमाना। पुण्यज्ञश्लोकं यजमानाय कृण्वती। गृणाहे घृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु। ध्रुवादिशां विष्णुपत्न्यघोरास्येशाना सहसो यामनोता। बृहस्पतिर्मातरि श्वोतवायुः सन्धुवाना वाता अभिनो गृह्णन्तु। वेष्टम्भो दिवो धरणः पृथिव्या अस्येशाना जगतो विष्णुपत्नी। शन्नो मित्रः शं वरुणः। शन्नो भवत्वर्यमा। शन्न इन्द्रो बृहस्पतिः। शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे। नमस्ते वायो। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि। ऋतं वदिष्यामि। सत्यं वदिष्यामि। तन्मामवतु। तद्वक्तारमवतु। अवतु माम्। अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। शं नो मित्रः शं वरुणः। शं नो भवत्वर्यमा। शं न इन्द्रो बृहस्पतिः। शं नो विष्णुरुरुक्रमः। नमो ब्रह्मणे। नमस्ते वायो। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं ब्रह्मावादिशम्। ऋतमवादिशम्। सत्यमवादिशम्। तन्मामावेत्। तद्वक्तारमावीत्। आवेन्मा। आवीद्वक्तारम्। ॐ शान्ति शान्ति शान्तिः। सहना भवतु। सहनौ भुनक्तु। सह वीर्यं करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम ऋषिभ्यो मन्द्रकृद्भ्यो मन्द्रपतिभ्यो मामामृषयो मन्द्रकृतो मन्द्रपदयः परा दुर्माहमृषेन् मन्द्रकृतो मन्द्रपदे परादां वैश्वदेवीं वाचमुद्यासगं शिवामदस्तां जुष्टां देवेभ्यः शर्म मे द्यौः शर्म पृथिवी शर्म विश्वमिदं जगत्। शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति। भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो न मदन्तो। ॐ शान्ति शान्ति शान्तिः। तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शं नो अस्त्वद्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। शं नो वातः पवताम्। मातरिश्वासन्नस्तपतु सूर्यः। अहानिशं भवन्तु नश्चगुं रात्रि प्रतिधीयता। शमुषानो व्युच्छतु शमादित्य उदेतु नः। शिवानश्चन्दमा भव सुमृडिका सरस्वती। माते व्योम सन्दृशी। यदायैवास्त्वशिवास्त्वमध्वा स्तुमन्तो भूयास्ममावास्तो शिष्मह्यवास्तः भूयाद् योऽस्मान् वेष्टयं च वयं वेष्मः। प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाश्चिष्मह्य प्रतिष्ठः स भूयाद् योऽस्मान् द्वेष्टियं च वयं द्विष्मः। आवादवाहि भेषजं विवादवाहि यद्रपा। त्वगं हि विश्वभेषजो देवानां दूत ईयसे। वाविभौ वादौ वाद आसिन्धुरापरावतः। दक्षं मे अन्य आवातु परा न्यो वातु यद्रपः। ततो वादते गृहे मृतस्य निधर्हितः। ततो नो देहि जीवसे ततो नो देहि भेषजम्। ततो नो मह आवह वाद आवादु भेषजम्। शम्भूर्मयो भूर्नो हृदे प्रण आयुगुंशितारिषत्। इन्द्रस्य गृहासितं त्वा प्रपद्ये सगुस्साश्वः। सहयन्मे अस्ति तेन। भो प्रपद्ये भुव प्रपद्ये सुव प्रपद्ये भोर्भुव सुव प्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्ये स्मानमखनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये। अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वताश्च यया वातस्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि। प्राणापानो मृत्योर्मापादं प्राणापानौ मामाशिष्टं मयि मेधां मयि प्रजां मयि दधातु मयि मेधां मयि प्रजां मयेन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सौर्यो भ्राजो दधातु। युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः। तन्नो मित्रो वरुणो मामहन्तामदत् सिन्धु पृथिवी उदद्योः। यानश्चित्र आभुवदूते सदा वृद्धः सखा। तया सचेष्टया वृता। त्वा सत्यो मदानां मगंहिष्ठो मत्सदन्धसः। दृढा च दारुज वसो। अभीषुणः सखीनामवित जरितृणा। सदां भवास्योतिभिः। वयः सुपर्णा उपसेदुरिन्द्रं। प्रियमेधर्षयो नाधमानाः। अपद्वान्तमोर्नहि पोर्भ्यचक्षुर्मम ध्यस्वान्निधयेव बद्धान्। शन्नो देवीरभीष्टय आपो भवन्तु पीतये। संयोरभिस्रवन्तु नः। ईशानावार्याणां क्षयन्तीश्चर्षणीनाम्। अपोयाचामि भेषजम्। सुमित्रा न आप ओषधयः सन्तु दुर्मित्रा तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं द्विष्मः। आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना। महेरणाय चक्षसे। यो वः शिवतमानसस्तस्य भाजय तेहनः। उशतीरिव मातरः। तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा। आपो जनयथा च नः। पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुजगुं शमयतो। अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं शमयतु। यो शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतो। पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मण शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः। तयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः। एह श्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मो तिष्ठन्तमनोत्तिष्ठन्तु मामाग श्रेश्च श्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः। उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य सुष्मे नोदस्थाममृतागुम् अनो। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत्। पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः शतं ब्रभ्रवाम शरदः शतमजिता स्याम शरदः शतं जोक्तसौर्य दृशे। य उदगान् महतोर्नवा विभ्राजमानः सलिलस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्। मनसा पुनातु। ब्रह्मणश्चोदन्यसि ब्रह्मण आणे स्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महेधारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगुं सदेवां यदहं वेद तदहं धारयामि मामद्वेषो दिवे स्रसत्। मेधा मनीषे मा विशतागं समीची भूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि सर्वमायुरयाणि। आभिर्गेर्भिर्यततो नवो नमाप्यायय हरिवो वर्धमानः। यदा स्तोतृभ्यो महिगो त्रारुजासि भूयिष्ठभाजो अधते स्याम। ब्रह्म प्रावासिष्मदन्नामाहासि। ॐ शान्ति शान्ति शान्तिः। शिक्षां याज्ञास्यामः। वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तस्येक्षाध्यायः। सहनौ यशः सहनो ब्रह्मवर्चसा। अथातः सगुंहिताया उपनिषदं व्याख्यास्यामः। पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधि प्रजमध्यात्मम् तामहासगुंहिता इत्याचक्षते। अथाधिलोकम् पृथिवे पूर्वरूपम् यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम्। अथाधिज्यौतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्यौतिषम्। अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् इत्यधिविद्यम्। अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्याधिप्रजम्। अथाध्यात्मम् अधराहणः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक् सन्धिः जिह्वासन्धानम् इत्याध्यात्मम्। इति मामहासगंहिताः। एवमेता महासगंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन स्ववर्गेण लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोभ्योऽध्यमृतोत्सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाया आवहं देवतन्वाना कुर्वाणाचीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा। आमायन्त ब्रह्मचारिण स्वाहा। यशो जने सानि स्वाहा। श्रेयोन्वस्य सोऽसानि स्वाहा। तन्त्वा भग प्रविशानि स्वाहा। क्षमा भग प्रविश स्वाहा। तस्मिन् सहस्रशाखे भगाहं त्वयमृज स्वाहा। यथापः प्रवतायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्त्व सर्वदा स्वाहा। प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भोर्भुवस्वभरिति वा एतास्तिस्रो व्याहृदयः। तासामुहस्मै तां चतुर्थीं माचमस्य प्रवेदयते मह इति तद्ब्रह्मा आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवयत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते। भोरिति वा अग्निः भुव इति वायुः सुवरित्यादित्याः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगंशे महीयन्ते। भूरिति वा ऋचः भुव इति सामाने सुवरिति यजोगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे भेदा महीयन्ते। भोरिति वै प्राणः भुव इत्यपानः स्वभरति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते। तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृदयः। यो वेद स वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति। स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते। व्यपोह्य शीर्षकपाले भोरित्यग्नौ प्रतितिष्ठति भुव इति वायौ स्वभरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्मराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्तथा भवति। आकाशशरीरं ब्रह्म सत्यात्मा प्राणारामं मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीनयोर्योपास्वा पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो। वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक्त्वक् कर्ममागं सज्ञस्नावास्थि मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्गं वा इदगं सर्वम् पाङ्क्ते नैव पाङ्क्तग् स्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनु हृदि हस्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानेति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधितरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नागो मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनेव स्वमृतमस्मि द्रविणगुं सवर्चसम् सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोच्चाचार्यों देवासिन मनशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्वं मा व्यवच्छेत्सीत् सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकगुं सुचरितानि तानि त्वयोपास्यानि नो इतराणि ये के चास्मच्छ्रेयागुंसो। ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेत्थाः अथाभ्याख्यातेषु एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेत्थाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचेतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावेत् आवीन् माम् आवेद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ब्रह्मविदाः प्राप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्दं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चितेति तस्माद् वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवे व्याश्रिताः। अथो अन्नेनैव जीवन्ते। अथैनदपि यन्त्यन्ततः अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते। सर्वं वै तेन्नमाप्नुवन्ते। ये प्राणं प्राणोपासते अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते। अन्नात् भूतानि जायन्ते जातान्यन्नेन तान्यन्नेन वर्धन्ते। अद्यतेति च भूतानि तस्मादन्नं तस्मादन्नं तदुच्यत इति। तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष तेनैष पूर्णः स वा एष पुरुषविद पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदाप्येष श्लोको भवति। प्राणन् देव अनुप्राणन्ति अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते। युषमुच्यते। सर्वमेव त आयुर्यन्ते ये प्राणं ब्रह्मोपासते प्राणो प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति। तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य यजुरेव शिरः दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति। तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् मनोमयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः। तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्म ज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्माद्विज्ञानमयात् अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो प्रश्नाः उत विद्वानमं लोकं प्रेत्य कश्चन गच्छति विद्वानमं लोकं प्रेत्य कश्चित् समश्नुत सोऽकामयत बहुस्यां प्रजायेयेति सतपोतप्यत सतपस्तप्त्वा इदगं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानग् स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगृह्येवायं लब्ध्वानन्दी भवति कोह्येव न्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन् न दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सो भयं गतो भवति यदा ह्येवैष एतस्मिन् नुदरमन्तरं कुरुते। अथ तस्य भयं भवति। तत्त्वेव भयं विदुषो मन्वानस्य। तदप्येष श्लोको भवति। भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मदग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति। सैषानन्दस्य मीमागुंसा भवति। युवा स्यात् साधु युवा ध्यायकः आश्रिष्ठो दृढिष्ठो बलिष्ठः। वाद्यम्। గంధము పూసే వేళ కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. గంధము పూసే వేళ కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా. అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా. ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా, ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా, దగ్గరి కన్నుల కంటే కమలము ఘనమా, గద్దరి కన్నుల కంటే కమలము ఘనమా. గంధము పూసే వేళ కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. బంగారు విట్టే వేళ పడతి నీ మేనింద, బంగారు నీ తను కాంతి ప్రతి వచ్చినా. బంగారు విట్టే వేళ పడతి నీ మేనింద, బంగారు నీ తను కాంతి ప్రతి వచ్చినా. ఉంగరాలేటికి నీ ఒడికప్పు వేళ, ఉంగరాలేటికి నీ ఒడికప్పు వేళ, పెంగళి మణులోని వేలిగోర బోలునా, పెంగళి మణులోని వేలిగోర బోలునా. గంధము పూసే వేళ కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. సవరమేటికినే జడియు నీ నెరులకు, సవరము నీ కొప్పు సరివచ్చినా. సవరమేటికినే జడియు నీ నెరులకు, సవరము నీ కొప్పు సరివచ్చినా. ఇవల జవులు నీకు నేలే వెంకటపతి, సవరని తెమ్మోవి సవి కంటేనా. ఇవల జవులు నీకు నేలే వెంకటపతి, సవరని తెమ్మోవి సవి కంటేనా. గంధము పూసే వేళ కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. గంధము పూసే వేళ కమ్మని మేనా.